लक्ष्मी स्तुति। लक्ष्मीं क्षीरसमुद्रराजतनयां, लक्ष्मीं क्षीरसमुद्रराजतनयां, श्रीरङ्गधामेश्वरीं, श्रीरङ्गधामेश्वरीं, दासीभूतसमस्तदेववनितां, दासीभूतसमस्तदेववनितां, लोकैकदीपाङ्कुरां, लोकैकदीपाङ्कुरां, श्रीमन्मन्दकटाक्षलब्धविभव, श्रीमन्मन्दकटाक्षलब्धविभव, ब्रह्मेन्द्रगङ्गाधरां, ब्रह्मेन्द्रगङ्गाधरां, त्वां त्रैलोक्यकुटुम्बिनीं, त्वां त्रैलोक्यकुटुम्बिनीं, सरसिजां वन्दे मुकुन्दप्रियां, सरसिजां वन्दे मुकुन्दप्रियां। इन् श्रीरङ्गधामेश्वरीं, धा इस् महाप्राणाक्षरम्। इन् दासीभूतसमस्तदेववनितां, भू इस् महाप्राणाक्षरम्। Labdha Vibhava has again Dha Mahapranaksharam as well as second Bha Mahapranaksharam, and Gangadharam has Dha Mahapranaksharam. Shall we chant it together? लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्।